ओम तच्छम्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सिं नोऽस्तु द्विपदे सिं चतुष्पदे ओम शांति शांति शांतिः अगुश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वहुतः संहृतं वृषदाज्यं वसोगुस्तागुश्चक्रे वायव्यान्नु आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतस्य कौ बाहु कौरूपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृताः ऊरु तदस्य यद्वैस्यः अध्यागुं शूद्रो जायत भूमिर्दिशस्रोत्रात्तु तथा लोकागमकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनु यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् प्रदिशश्च स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं नमोऽस्तु द्विपदे चतुष्पदे ओम शांति शांति शांतिः महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यं भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदापापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सु वरोम् अधैतं विष्णवे चरुन्निर्वपान्ततः प्रतिष्ठति श्रोत्रजुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्।